ओम श्री परमात्मने नमः। अदः प्रथमोऽध्यायः अर्जुन विषाद योगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेताय उत्सवः मामकाः पाण्डवाश्चैव किम कुर्वत संजय। संजय उवाच दृष्ट्वा तु पाण्डवानीकं द्यूतं दुर्योधनस्तदा आचार्योपसंगम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं चमूं द्यूतां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा मये श्वासा भीमार्जुन समायुधि युयुधानो विराटश्च कृपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौरौर्ध्वोपदेयाश्च सर्वे महारथाः अस्माकं तु विशिष्टाय तानि भोजद्विजोत्तमा नायका मम सैन्यस्य सञ्ज्ञातं ताण्डवीर्यते भवान् भीष्मस्तकर्णश्च कृपस्तसमितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदध्ये दत्तजीवितान् नानाशस्त्रप्रहरणा सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम् अपर्याप्तं त्विदमे देश बलं भीष्माभिरक्षितम्।